हरि ओम श्री गुरुभ्यो नमः। श्री सीतालक्ष्मणभरतशत्रुघ्नसमेत श्रीरामचंद्र स्वामिने नमो नमः। श्रीमद् वाल्मीकि रामायणं सुन्दरकाण्डं द्वाविंश सर्गः अवधिविधानम्। सीतया वचनं श्रुत्वा परुषं राक्षसादिभः प्रत्युवाच ततः सीतां विप्रियं प्रियदर्शनां यथा यथा सान्त्वयिता वश्या स्त्रीणां तथा तथा यथा यथा प्रियं भक्ता परिबोधस्तथा तथा सन्नियच्छति मे क्रोधं त्वयि कामासमुत्थितः द्रवदो मार्गमासाद्य हयानिव सुसारथी वामः कामो मनुष्याणां यस्मिन् किल निबध्यते जने तस्मिन् स्तनो कुक्रोशा स्नेहश्च किल जायते एतस्मात् कारणात् न त्वां घातयामि वरानिने पदार्थ अवमानार्हं मिथ्या प्रव्रजिते रथं परुषाणीह वाक्यानि यानि यानि ब्रवीषि मां तेषु तेषु वधो युक्तः तव मैथिली दारुणः एवमुक्त्वा तु वैदेहीं रावणो राक्षसादिवः क्रोधसम्भ्रमसंयुक्तः सीतामुत्तरमब्रवीत् द्वौ मासो रक्षितव्यो मे यो अवदिष्टे मया कृतः ततः शयनमारोह मम त्वं वरवर्णिने द्वाभ्यामूर्ध्वं तु मासाभ्यं भर्तारं मामनिच्छितिं मम त्वां प्रातराशाक्ते सूदासे सन्धिखण्डशः तां तर्ज्यमानं सम्प्रेक्ष्य राक्षसेन्द्रेण जानकीं देवगन्धर्वकन्यास्ता विषेदुर्विहृते क्षणाम् ओष्ठप्राकारैरवरा नेत्रैर्वक्त्रैस्तथा पराः सीतामाश्वसयामासा सुस्तर्जितां तेन रक्षसां ताभिराश्वासिता सीता रावणं राक्षसाधिपम् उवाचात्महितं वाक्यं वृत्तसौन्दर्यगर्वितं नूनं न ते जनकश्चिदस्ति निःश्रेयसे निःश्रेयसे स्थितः निवारयिर्यो न त्वं कर्मणोऽस्माद् विगर्हितात् मां हि धर्मात्मना पत्नीं शचीमिव शचीपतेः त्वदन्यस्त्रीषु लोकेषु प्रार्थयेन् मनसापि कः राक्षसाधम रामस्य भार्याममिततेजसः उक्तवानसि यत्पापं क्व गतस्तस्य मोक्ष्यसे यथा दृप्तश्च मादङ्गः सशश्च सहितो वने तथा दुरितवद् रामस्त्वं नीच शशवत् स्मृतः स त्वम् इक्ष्वाकुनाथं वै क्षिपन्निह न लज्जसे चक्षुषोर्विषयं तस्य न तावत् उपगच्छसि इमे ते नयने क्रूरे विरूपे कृष्णपिङ्गले छिदो न पतिते कस्मान्माम् अनार्य निरीक्षितः तस्य धर्मात्मना पत्नीं स्नुषां दशरथस्य च कथं व्याहरतो मां ते न जिह्वा पापशीच्यते असन्देशातु रामस्य तपसश्चानुपालनात् न त्वां कूर्मी दशग्रीवा भस्मार्हतेजसा नापहर्तुमहं शक्या तस्य रामस्य धीमतः विधिस्तव वधार्थाय विहिता नात्र संशयः शूरेण धनधा भ्राता बलै समुदितेन च अपोह्य रामं कस्माद्धि दारचौर्यं त्वया कृतं सीतया वचनं श्रुत्वा परुषं राक्षसादिवः विवृत्य नयने क्रूरे जानकीमन्ववैक्षताम् नीरजीमुदसङ्गासो महाभुजशिशोरथः सिंहसत्त्वगती श्रीमन् दीप्तजिह्वाग्रलोचनः चलाग्रमुकुटप्रांशु चित्रमाल्यानुलेपनः रक्तमाल्यम्बरधर तप्ताङ्गदविभूषणः श्रोणीसूत्रेण महदा मेजकेन सुसंवृतः
अमृतोत्पादनद्धेन भुजगेनेव मन्दरः ताभ्यां सपरिपूर्णाभ्यां भुजाभ्यां राक्षसेश्वरः शुशुभे अचलसङ्काशः शृङ्गाभ्यामिव मन्दरः तरुणादित्यवर्णाभ्यां कुण्डलाभ्यां विभूषितः रक्तपल्लवपुष्पाभ्याम् अशोभ्याभाम् इवाचलः स कल्पवृक्षप्रतिमो वसन्त इव मूर्तिमान् श्मशानचैत्यप्रतिमो भूषितोऽपि भयङ्करः अवेक्षमाणो वैदेहीं कोपसंरक्तलोचनः उवाच रावणं सीतां भुजङ्ग इव निःश्वसन् अनेयानाभिसम्पन्नम् अर्थहीनमनुव्रते नाशयाम्यहमद्य त्वां सूर्या सन्ध्यामिवामिवौजसाम् इत्युक्त्वा मैथिलीं राजा रावणाशत्रुरावणः सन्दिदे स ततः सर्वा राक्षसीर्घोरदर्शनाः एकाक्षीमेककर्णं च कर्णप्रावारुणं तथा गोकर्णीं हस्तिकर्णीं च लम्बकर्णीमकर्णिकाम् अस्तिपाद्यश्वपाद्यो च गोपादिं पादचूडिकाम् एकाक्षीमेकपादिं च पृथुपादीमपादिकाम् अधिमात्रशिरोग्रीवाम् अमिताकुचोदरीम् अधिमात्रास्य नेत्रां च दीर्घजिह्वामजिह्युगाम् अनासिकां सिंहमुखीं गोमुखीं सुकरीमुखीं यथा मद्वशका सीता क्षिप्रं भवति जानकी तथा कुरुत राक्षस्यः सर्वा क्षिप्रं समेत्य च प्रतिलोमानुलोमैश्च सामदानादिभेदनैः आवर्तयत वैदेहीं दण्डस्योद्यवनेन च इति प्रतिसमादिश्य राक्षसीन्द्रा पुनः पुनः काममन्युपरीतात्मा जानकीं पर्यतर्चयत् उपगम्य ततक्षिप्रं राक्षसी धान्यमालिने परिष्वज्यादशग्रीवम् इदं वचनमब्रवीत् मया क्रीडमहाराज सीतया किं तवानया विवर्णया कृपणया मानुष्या राक्षसेश्वरः नूनमस्य महाराज न दिव्यान् भोगसत्तमान् विदधात्यमरश्रेष्ठः तव बाहुबलार्जितान् अकामं कामयानस्य शरीरमुपदप्यते इच्छन्तीं कामयानस्य प्रीतिर्भवति शोभना एवमुक्तस्तु राक्षस्य समुक्षिप्तत्सदोपरीं प्रहसन्नेकसङ्काशो राक्षसास निवर्त्यताम् प्रस्थितः स दशग्रीवः कम्बयन्निव मेदिनीं ज्वलद्भास्करवर्णाभं प्रविवेशनिवेशनं देवगन्धर्वकन्याश्च नागकन्याश्च सर्वतः परिवार्य दशग्रीवं विविशोस्तद्गृहोत्तमम् स मैथिलीं धर्मपरामवस्थितां प्रवेपमानां परिभस्य वा रावणः विहाय सीतं मदनेन मोहितः स्वमेव वैष्णवप्रविवेशभास्वरम् इति श्रीमद् रामायणे सुन्दरकाण्डे द्वाविंशः सर्गः। हरे राम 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 हरे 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 कृष्ण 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 हरे हरे सर्वं श्रीकृष्णार्पणमस्तु।